सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सहजता। पूर्वं बर्मादेशे बौद्धभिक्षुः कश्चन आसीत्। उत्तमः कलाकारः सः। कस्यचन बौद्धालयस्य निर्माणविन्यासं करोति स्म। स्वकार्ये तस्य महती श्रद्धा। भवननिर्माणं समाप्तप्रायमासीत्। शताधिकाः जनाः प्रत्यहं भवनं द्रष्टुम् आगच्छन्ति स्म। तथा आगतेषु कश्चन निरुद्योगी बहूनि दिनानि यावत् तत्रैव स्थितवान्। भिक्षोः कार्यं प्रशंसन् तस्य कार्येषु सहकुर्वन् सः काले काले परिष्कारार्हान् अंशानपि ज्ञापयति स्म। भवनस्य मुख्यप्रवेशद्वारस्य विन्यासः निर्मातव्यः आसीत्। श्वेतपटस्य उपरि यदा भिक्षुः विन्यासं रचयितुम् आरब्धवान् तदा निरुद्योगी तस्य पृष्ठतः एव स्थितः आसीत्। भिक्षुणा कश्चन विन्यासः रचितः। अनुक्षणं निरुद्योगी एतस्य औन्नत्यम् अधिकम् इति अकथयत्। भिक्षुणा अन्यत् चित्रं रचितं। तस्य वैशाल्यम् आक्षिपत् निरुद्योगी। अन्यत् अरचयत् भिक्षुः। तत्रापि निरुद्योगिनः आक्षेपः आसीतेव। एवमेव शताधिकानि चित्राणि रचितानि चेदपि तत्र सर्वत्र दोषः दर्श्यते स्म निरुद्योगिना। मासा अतीताः। समग्रस्य भवनस्य निर्माणार्थं यावान् समयः यापितः तस्य अर्धभागः द्वारविन्यासनिर्माणाय एव यापितः आसीत्। तथापि न सिद्धः विन्यासः। एतस्मात् नितरां खिन्नः अभवत् भिक्षुः। स्वस्य कुशलतायाः विषये एव स्वयं स संशयग्रस्तः जातः। विन्यासरचनाय विनियुज्यमानाः सर्वे पटाः समाप्ताः। ऋते एकस्मात् पटात्। विपणिं गत्वा पटान् आनेतुं निरुद्योगिनं प्रेषितवान् भिक्षुः। एकाकिना विष्णुना उपविश्य विन्यासः रचितः। होरामात्राभ्यन्तरे रचितं तत् चित्रम् अत्यद्भुतमासीत्। अतः भिक्षुः नितरां सन्तृप्तः। तावता विपणितः प्रत्यागतः निरुद्योगी चित्रं दृष्ट्वा बहुधा अश्लाघत। अल्पे एव काले अद्भुतं चित्रं रचितं भवता। अस्य यशसः रहस्यं किम् इति पृष्टं तेन। तदा भिक्षुः अवदत्, एतावन्ति दिनानि तव प्रीत्यार्थं मया चित्राणि रचयन्ते स्म। स यत्नः मम सहजताम् अनाशयत्। तव अस्तित्वं मया न विस्मर्यते स्म। अद्य अहं स्वकार्ये सर्वं विस्मृतवान्। केवलस्य आत्मसन्तोषस्य निमित्तम् अहं कार्यं कृतवान्। तस्मात् उत्तमविन्यासः रचितः अभवत्। यावत् अन्यस्य प्रीत्यर्थं कार्यं क्रियते तावत् अस्माकं कार्यं श्रेष्ठं न भवति। आत्मसन्तोषार्थं कृतं कार्यं भवति श्रेष्ठम् इति।